സദാശിവസമാരംഭാം ശങ്കരാചാര്യമധ്യമാം അസ്മദാചാര്യപര്യന്താം വന്ദേ ഗുരുപരമ്പരാം. ശ്രീഗുരോശ്ചരണാംഭോജം യസ്യാം ദിശി വിരാജത്തെ തസ്യൈ ദിശേ നമസ്കുർമ കായേന വചസാ ധിയാ. യോന്തഃ പ്രവിശ്യ മമ വാചമിമാം പ്രസുപ്താം സഞ്ജീവയത്യഖിലശക്തിധരസ്വധാംനാ. അന്യാശ്ച ഹസ്തചരണശ്രവണത്വഗാദീൻ പ്രാണാൻ നമോ ഭഗവതേ പുരുഷായ തുഭ്യം. നമോ നമഃ ശ്രീ ഗുരുപാദുകാഭ്യാം. പാർത്ഥായ പ്രതിബോധിതാം ഭഗവതാ നാരായണേന സ്വയം വ്യാസേന ഗ്രഥിതാം പുരാണമുനിനാ മധ്യേ മഹാഭാരതം. അദ്വൈതാമൃതവർഷിണീം ഭഗവതീം അഷ്ടാദശാധ്യായിനീം അംബ ത്വാം അനുസന്ദധാമി ഭഗവദ്ഗീതേ ഭവദ്വേഷിണീം. അത്ര അസ്മിൻ മഹാവിദ്യാലയെ ഭഗവദ്ഗീത ഭാരതീയ ജ്ഞാനാലോക ഇത്യസ്മിൻ വിഷയെ ഏകദിവസീയ വിചാരഗോഷ്ഠി അത്ര മഹാത്മന കെജമ്പാടി സുബ്രഹ്മണ്യ ഭട്ട് മഹാഭാഗേന സമുദ്ഘാടിത. തസ്മൈ മഹോദയായ പ്രഥമം താവത് മമ നമസ്കാരഃ. ഏവമേവ അന്യേ ജ്യേഷ്ഠാഃ ശ്രേഷ്ഠാഃ സംസ്കൃതപ്രണയിന ഭഗവദ്ഗീതാ സമുപാസകാഃ അത്ര ഉപസ്ഥിതാഃ. തേഭ്യഃ സർവേഭ്യഃ ദേശഭക്തേഭ്യഃ മമ പ്രണാമാഃ. മമ അത്ര ആഗമനസ്യ കാരണം ന കേവലം ഏകാ വിചാരഗോഷ്ഠി, പ്രപ്രഥമ കാരണം മമ പ്രിയ ശിഷ്യഃ കൃഷ്ണപ്രസാദഃ ഏവ അസ്യ മഹാവിദ്യാലയസ്യ പ്രാംശുപാലഃ ഇതി മുഖ്യം കാരണം. ദ്വിതീയം കാരണം അഹം യദാ മഞ്ചേശ്വരം കുരുടപ്പദവ് മഹാവിദ്യാലയെ വിഠലശാസ്ത്രി സ്മാരക പ്രൗഢശാലായാം സംസ്കൃത അധ്യാപകः ആസം. തദാ രാഷ്ട്രീയ സ്വയംസേവക സംഘസ്യ കാര്യകർത്താ ആസം. തദാ അത്യന്ത പ്രേരണാദായകः ഭാഷണകർത്ത ആസീത് കല്ലടക പ്രഭാകര മഹാശയः. മഹാൻ പ്രഭാഷക, മഹത് പ്രേരണാദായക. പുത്തൂർ വിവേകാനന്ദ കോളേജ് തത്ര ദിനത്രയസ്യ ഏക कार्यक्रमः आसीत्, एकः समावेशः आसीत्. तत्रैव प्रभाकर महाशयस्य प्रथमदर्शनं
पुनः मध्ये मध्ये सङ्घकार्यक्रमे पश्यामि स्म। एवं प्रभाकरभट् महोदयं पश्यामः इति एकः आग्रहः। पुनः अहं यदा एतस्य ब्रोषर् दृष्टवान् तदानीम् अहं केजम्बाडि सुब्रह्मण्यभट् महोदयः अपि उपस्थितः भवति इति ज्ञात्वा महान् आनन्दः। कारणं कुरुडपदौ ग्रामे सर्वत्र सङ्घकार्यक्रमे गच्छामि स्म रविनारायणभट् महोदयेन सह, नन्दोडि सुब्रायभट् महोदयेन सह, एवं नटराजमहाशयः, एवं बहवः आसन्। तस्य कारणेन अहम् अत्र आगतः। भगवद्गीता सेमिनार् द्वितीयविषयः, एतत् सर्वं मम प्रथमविषयः। भवतां सर्वेषां दर्शनेन महान् आनन्दः। अत्र आगत्य प्रातः शिशुमन्दिराणि गत्वा दृष्टवान्। अद्भुतकार्यक्रमः अथवा अद्भुतप्रभावः अनुभूतः मया। लघु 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 छात्राः संस्कृते स्वागतं वदन्ति, संस्कृते कथां वदन्ति, संस्कृते अभिनयगीतं दर्शयन्ति। सर्वमपि एक आनन्दस्य अद्भुतस्य विषयः। केरळे कुत्रापि एतादृशं दृश्यं नैव द्रष्टुं शक्नोमि। अतः अस्य महाविद्यालयस्य, अस्य विद्यालय संस्थायाः ये कार्यकर्तारः सन्ति तेभ्यः सर्वेभ्यः प्रथमं तावत् अभिनन्दनानि। भवतु, अहं साक्षात् विषयं प्रविशामि, यतः समयः अत्यल्पः। विषयः महान् विषयः। गीता सुगीता कर्तव्या किमन्यैः शास्त्रविस्तरैः या स्वयं पद्मनाभस्य मुखपद्मात् विनिसृता। गीतायाः वैशिष्ट्यं किम्? भगवद्गीतायाः वैशिष्ट्यं पद्मनाभस्य मुखपद्मात् विनिसृता। साक्षात् भगवतः श्रीकृष्णस्य उपदेशः। तदेव अस्माकं सर्वेषां सौभाग्यम्। मम संस्कृतभाषणं सर्वे अवगच्छन्ति? मम संस्कृतम् अवगच्छन्ति वा न अवगच्छन्ति? अहं भावयामि प्रायः सर्वेपि संस्कृतसम्बद्धाः इति। यतः महाविद्यालयः तादृश प्रभावशाली महाविद्यालयः। किम्? भवतु। अहं तु 5 वर्षाणि कुरुडपदौ ग्रामे आसम्। तदानीं तत्र कन्नडभाषां किञ्चित् किञ्चित् पठितवान्। यतः मम छात्राः मलयाळं न जानन्ति, छात्राः तुळुभाषां जानन्ति अथवा कन्नडभाषां जानन्ति। अगतिकगत्या अहं कन्नडं पठितवान्। अन्य उपायः नास्ति इति कारणेन अहं कन्नडभाषां
पठितवान् मम प्रियदिनपत्रिका आसीत् होसदिगन्त इति प्रतिदिनं होसदिगन्तं पठित्वा अहं कन्नड पठितुं लेखितुमपि अधीतवान् किन्तु मम कन्नडभाषा केवलं सम्भाषणाय न तु प्रभाषणाय सम्भाषणं भिन्नं प्रभाषणं भिन्नं तेन कारणेन अहं साहसं न करोमि अत्यन्त सरल संस्कृतभाषया विषयोपस्थापनं करोमि भवन्तः सर्वेपि सावधानाः शृण्वन्तु यतः वयं सर्वत्र वदामः सर्वे संस्कृतम् अवगच्छन्ति सर्वे सरल संस्कृतं जानन्ति यतः सर्वेषां भारतीयानां रक्ते संस्कृतमस्ति सर्वेषां भारतीयानां हृदये संस्कृतमस्ति सर्वभारतीयभाषासु संस्कृतम् अस्ति अदेव अहं सरलसंस्कृतभाषया आरब्धवान् भवतु अत्र विषयः एवं दत्तः अस्ति भगवद्गीतायाः विभिन्नविषयाः डाइवर्सिटी ऑफ थीम्स इन भगवद्गीता भगवद्गीतायां किं किम् अस्ति भगवद्गीतायां किं किम् अस्ति इति प्रश्नस्य अपेक्षया भगवद्गीतायां किं किं नास्ति इति प्रश्नः एव उचितः यतः भगवद्गीतायां सर्वम् अस्ति भगवद्गीतायां सर्वमपि अस्ति अतएव भगवद्गीता किञ्चिदधीता गंगाजललवकणिका पीता सकृदपीयेन मुरारिसमर्चा क्रियते तस्य यमेन न चर्चा इति शंकराचार्य स्वामिपादाः भजगोविन्दम् इति लघुग्रन्थे भवतु अत्र भगवद्गीता समत्वं बोधयति वयं सर्वे समानाः इदानीं कजम्बाडी महोदयः उक्तवान् अयं निजः परो वेति गणना लघुचेतसाम् उदारचरितानां तु वसुधैव कुटुम्बकम् अयमेव सिद्धान्तः सार्वलौकिक समभावना गीतायां दृश्यते विद्या विनय संपन्ने ब्राह्मणे गविहस्तिनि शुनि चैव स्वपाके च पंडिताः समदर्शिनः कः अर्थः कोऽपि विद्या विनय संपन्नः भवतु पंडितः भवतु पामरः भवतु धनिकः भवतु दरिद्रः भवतु ब्राह्मणः भवतु चण्डालः भवतु किन्तु ये पंडिताः सन्ति ये ज्ञानिनः सन्ति तेषां पुरतः सर्वे अपि समानाः तादृशी समभावना भगवद्गीतायाः वैशिष्ट्यम् अत्र वयं भारते किं पश्यामः सर्वत्र भेदभावनां पश्यामः परस्पर कलहं पश्यामः यदि वयं भगवद्गीतां पठामः तो भगवद्गीतायाः अनुसन्धानं कुर्मः तर्हि अस्माकं भेदभावना गच्छति सर्वेपि समानाः उत्तमभक्तस्य लक्षणं किम् इति भगवद्गीता बोधयति 12
अध्याये भक्तियोगे समशत्रौ च मित्रे च तथा मानापमानयोः शीतोष्णसुखदुःखेषु समसङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतस्थिरमति भक्तिमान् मे प्रियो नरः. बहुश्लोकाः सन्ति. तत्र सर्वत्रापि वयं सर्वेपि समानाः. उत्तमभक्तः भेदभावनां न प्रदर्शयेत्. श्रीमद्भागवते दशमस्कन्धे 14 अध्याये भगवान् उद्धवम् उपदिशति. निरपेक्षं मुनिं शान्तं निर्वैरं समदर्शनम् अनुव्रजाम्यहं नित्यं ऊयेत्यङ्घ्रिरेणुभिः. उत्तमभक्तः निरपेक्षः, न किमपि काङ्क्षते, मौनी भवति, शान्तः भवति. यस्य कस्यापि उपरि शत्रुभावना नास्ति. निर्वैरं समदर्शकः भवति उत्तमभक्तः. वयं भक्तः इति श्रवणमात्रेण वयं किं चिन्तयामः? यः प्रातः स्नानं करोति, उत्तमवस्त्रं धरति, मन्दिरं गत्वा प्रार्थनां करोति, सः एव भक्तः. नैव. स्नानं वा मन्दिरगमनं वा भक्तस्य लक्षणं नास्ति. भज सेवायाम् इत्येव भक्ति इत्यस्य निर्वचनं. वर्ब् रूट् धातु किमस्ति? भज सेवायां. तर्हि कः भक्तः? यः सेवां करोति सः एव भक्तः. यः मन्दिरं गत्वा प्रार्थनां करोति, पायसं खादति, सः भक्तः इति न चिन्तनीयम्. तितिक्षवः कारुणिकाः सुहृदः सर्वदेहिनाम् अजातशत्रवशान्ताः साधव साधुभूषणाः इति भागवते कपिलोपदेशे वयं पश्यामः. एवम् उचिता भक्तिः का, उत्तमभक्तिः का इति गीता अस्मान् पाठयति. एवमेव धर्मबोधः. इदानीं प्रास्ताविक अथवा मुख्य कुञ्चिका भाषणे वयं श्रुतवन्तः धर्मस्य महत्त्वं किमिति. भगवद्गीता अस्मान् बोधयति मम धर्मः कः. धर्म इति आरभ्य मम इति समाप्यते. धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवः मामका पाण्डवाश्चैव किम् अकुर्वत सञ्जय इति गीतायाः आरम्भः. धर्म इति अन्तिमश्लोकः. यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धर तत्र श्री विजयो भूत ध्रुवा नीतिर्मतिर्मम. मम इत्यस्ति. तर्हि गीतायाः मुख्यः उपदेशः कः? मम धर्मः. मम धर्मः कः? गीता वदति स्वधर्मे निधनं श्रेयः परधर्मो भयावहः. स्वधर्मे निधनं, स्वधर्मपरिचरणं करणीयं, स्वधर्मपालनं करणीयं. पुत्रः पुत्रधर्मं पालयेत्, पिता पितृधर्मं पालयेत्, राजा राजधर्मं पालयेत्, प्रजा प्रजाधर्मं पालयेत्. यदि वयं सर्वेपि धर्मपालनं कुर्मः तर्हि समाजः उद्धृतः भवति. अन्यत् यत्किमपि करणीयं नास्ति. एकैका व्यक्तिः स्वीयं धर्मं पालयेत्, पर्याप्तं. तेन धर्मः रक्षितः भवति. यदि धर्मः रक्षितः भवति तर्हि वयमपि रक्षिताः भवेम. प्रसिद्धमस्ति धर्मो रक्षति रक्षितः. कः अर्थः? यदि धर्मः रक्षितः भवति तर्हि वयं सर्वेपि रक्षिताः भवेम. एवं कः धर्मः? अस्माकं विशिष्टः कश्चित् धर्मः अस्ति. आहार निद्रा भयमैथुनं च
സാമാന്യമേതത് പശുഭിർനരാണാം ധർമ്മോ ഹി തേഷാം അധികോ വിശേഷ ധർമ്മേണ ഹീനാ പശുഭിः സമാന. ഏവം ആഹാരനിദ്ര ഭയമൈഥുനം സർവേഷാം പ്രാണിനാം അസ്മാകം കശ്ചിത് വിശേഷധർമ്മഃ അസ്തി തേന ധർമ്മേണൈവ അഥവാ തേന ധർമ്മപാലനേനൈവ സമാജഃ രക്ഷിതഃ ഭവതി. അതേവ മഹോദയേന ഉക്തമാസീത് ന രാജ്യം ന ച രാജാസീത് ന ദണ്ഡോ ന ച ദണ്ഡിക ധർമ്മേണൈവ പ്രജാ സർവാ രക്ഷന്തി സ്മ പരസ്പരം താദൃശഃ കാലഃ ആസീത്. ധർമ്മബോധഃ ഏവ അസ്മാൻ സർവാനപി പാലയതി. താദൃശധർമ്മം സ്വധർമ്മം ഭഗവദ്ഗീത അസ്മാൻ ബോധയതി. പുനഃ വിഷയാः बहवः सन्ति. द्वित्रिविषयम् अत्र सूचयामि. कर्मयोगः भगवद्गीतायाः विशिष्ट उपदेशः. कर्मयोगः इत्युक्ते कः अर्थः? निष्कामकर्म. कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूः मा ते सङ्गोस्त्वकर्मणि. कर्म आचरतु किन्तु तस्य फलं कीदृशं भवति, कदा लभ्यते, कथं लभ्यते, कुतः लभ्यते, कः ददाति, पूर्णं ददाति वा अर्धं ददाति वा, मम समयः नष्टः भवति वा इति न चिन्तनीयम्. वयं अस्मत् कर्म वयम् आचरामः, फलं तु अवश्यमागच्छति. कारणं किं? सुकृतं दुष्कृतं चैव कर्तारम् अनुगच्छति. सुकृतं दुष्कृतं चैव कर्तारम् अनुगच्छति. यः उत्तमकर्म आचरति तस्य उत्तमफलं लभ्यते. न केवलम् अस्मिन् जन्मनि, जन्मान्तरे अपि लभ्यते, जन्मजन्मान्तरेषु अपि लभ्यते. अतः निष्कामकर्म आचरणीयम्. इदानीं कलिकाले निष्कामकर्म नास्ति, निष्कर्मकाम. निष्कामकर्म नास्ति, किमस्ति? निष्कर्मकाम. वयं कर्म न आचरामः, किन्तु किम् आवश्यकम्? अवश्यं तस्य फलम् आवश्यकं. केरळे बहु प्रसिद्ध एकः कार्यक्रमः अस्ति, नोक्कुकूली इति तस्य नाम. किं नाम? नोक्कुकूली इति मलयाळभाषायां. तत्तु निष्कर्मकाम इति. एतत् निष्कर्मकाम इति मम वचनं नास्ति, माननीय परमेश्वरजी वचनमेव. माननीय परमेश्वरजी मध्ये मध्ये वदति, निष्कर्मकाम अस्तं गतम्. इदानीं निष्कर्मकाम एव अस्ति, निष्कामकर्म नास्ति. सर्वेपि पश्यन्ति. नोक्कुकूली इत्युक्ते आगत्य ते पश्यन्ति, कार्यं न कुर्वन्ति. अन्ते किं पृच्छति? वेतनं, फलं, धनं पृच्छति. केरळस्य एकवैशिष्ट्यं. किमर्थम् उक्तवान्? वयं सर्वेपि भगवद्गीतां पालयामः. भगवद्गीता किम् उपदिशति? निष्कामकर्म उपदिशति. तेन फलितांशः द्विगुणितः भवति, द्विगुणितः त्रिगुणितः भवति. अतः कर्मयोगः. योगः इत्युक्ते कः अर्थः? योगः इत्युक्ते अस्मान् योजयति ईश्वरं प्रति, ईश्वरसाक्षात्कारं प्रति, भगवत् समीपम् अस्मान् योजयति. युजि योजने इति योगः. एवं योगः इत्युक्ते ईश्वरं प्रति नयति. यत् कर्म प्रवृत्तितः निवृत्तिं गच्छति तानि निष्कामकर्म भवति, कर्मयोगः भवति. यत् ज्ञानं भगवत् साक्षात्कारं नयति, ज्ञानयोगः. या भक्तिः निष्कामभक्तिः अस्ति, सः भक्तियोगः भवति. एवमेव शरीरमपि धर्मसाधनमस्ति. शरीरमाद्यं खलु धर्मसाधनम् इति कालिदासः. एवं शरीरमपि
धर्मसाधनं ततः शरीरस्यापि पुष्टिः आवश्यकी आरोग्यम् आवश्यकम् अतः यमनियमासन प्राणायाम प्रत्याहार धारणा ध्यान समाधयः इति अष्टाङ्गयोगः अष्टाङ्गयोगस्यापि मूलसिद्धान्तः भगवद्गीतायामेव एवम् अस्माकम् आचार अनुष्ठानादिकं सुसम्पन्नं भवति तत्र एक विशेष उपदेशमपि उक्त्वा समापयामि युक्ताहार विहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः भगवद्गीतायाः अतिप्रधान एक सिद्धान्तः आहारः युक्तः भवेत् युक्ताहारः कारणम् आहारे एव अस्मत् स्वभावं निश्चिनोति अयं कीदृशः अयं सात्विकः वा राजसः वा तामसः वा इति रजोगुण सत्वगुण रजोगुण तमोगुण युक्त व्यक्ति निर्माणं कः करोति आहारे एव तो आहारस्य बहु प्राधान्यमस्ति इदानीं केरळे अहं पश्यामि कन्याकुमारी पारशालातः मञ्जेश्वरपर्यन्तं सर्वत्रापि अस्माकं केरलीय भोजनं समाप्तम् इदानीम् अरेबियन् भोजनमेव तत्र इदानीं सर्वत्र अत्र अहं कथमिति अहं न जानामि किन्तु केरळे सर्वत्रापि अरेबि जनानां मांसभोजनम् एव तत्र अत्यन्त जनप्रियभोजनम् अस्माकं दौर्भाग्यमेव कारणं किं ये जनाः अरब् भोजनं कुर्वन्ति मांसभोजनं सर्वदा कुर्वन्ति तेषां स्वभावः अपि अवश्यं दूषितः भवति तेन समाजः दूषितः भवति व्यक्तिदोषः समाजे आगच्छति समाजदोषः राष्ट्रं प्रति गच्छति अत एव भोजनमपि बहु प्रधानं युक्ताहार विहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः अतः अस्माकं प्रातरारभ्य रात्रिपर्यन्तं यद्यत् वयं कुर्मः तत्सर्वमपि समाजहिताय अस्ति वा प्रतिदिनं चिन्तनीयं प्रत्यहं प्रत्यवेक्षेत नरश्चरितमात्मनः किं नु मे पशुभिस्तुल्यं किं नु सत्पुरुषैरिति प्रत्यहं प्रत्यवेक्षेत प्रतिदिनं चिन्तनीयम् अहं किं करोमि अहं समाजहितं करोमि वा अहं केवलं स्वार्थं व्यक्तिहितम् आचरामि वा तादृशचिन्तनेन व्यक्तिपरिवर्तनं भवति भावात्मकपरिवर्तनं पॉजिटिव चेञ्ज् अवश्यमागच्छति एवं भावात्मकपरिवर्तनेन व्यक्तिनिष्ठपरिवर्तनेन अवश्यं समाजे अपि तत्परिवर्तनम् आगच्छति अतः भगवद्गीतायां ज्ञानयोगः भवतु कर्मयोगः भवतु भक्तियोगः भवतु राजयोगः भवतु अथवा भगवद्गीतागत आहारसिद्धान्तः भवतु व्यवहारसिद्धान्तः भवतु कथं व्यवहर्तव्यम् इत्यस्य उदाहरणमेव अर्जुन विषादयोगः वस्तुतया विषादयोगः नास्ति विषादरोगः अस्माकं सर्वेषां विषादरोगः किन्तु गीतायां विषादयोगः कारणं किं भगवतः पुरतः एव अस्ति श्रीकृष्णस्य पुरतः एव सः विषादरोगी अर्जुनः अस्ति अतः विषादरोगः परिवर्तितः विषादयोगः कारणं किं योगः एकैकम् ईश्वरं नयति अर्जुनस्य विषादयोगः अपि एवमेव पुनः अत्र अस्माकं भारतीय ज्ञानपरम्परायाः सर्व उदाहरणान्यपि अत्र वयं द्रष्टुं शक्नुमः अतएव इदानीं सर्वत्रापि IKS इंडियन नॉलेज सिस्टम IKS भगवद्गीतायां IKS श्रीमद्भागवते IKS रामायणे इति विभिन्न गोष्ठ्यः सर्वत्र प्रचलन्ति अत्र भगवद्गीतायामपि भारतीय विज्ञानधारा यथेच्छं वयं द्रष्टुं शक्नुमः अतएव
സർവത്ര ഭഗവത്ഗീതായാः പ്രസാരः अस्माभिः करणीयः तत्र केवलमेक ज्ञानं वयं न स्थापयामः छात्रः अथवा शिष्यः गुरुः गुरुशिष्ययोः परस्पर संवादः अस्ति भारतीय परंपरा एवमस्ति न केवलं शिक्षकस्य अथवा अध्यापकस्य भाषणं गीतायाम् एवमेव गीतायां संपूर्ण स्वातन्त्र्यमस्ति कस्य शिष्यस्य शिष्यः किमपि पृच्छतु चिन्ता नास्ति पुनः गुरुः उपदिशति तत्रापि गुरुः यत् उपदिशति तत् पालनीयमेव नास्ति भवतः इच्छा यथेच्छसि तथा कुरु विमृश्य एतत् अशेषेण विमृश्य यथेच्छसि तथा कुरु तादृशं स्वातन्त्र्यं शिष्यस्वातन्त्र्यं लोके अन्यत्र कुत्रापि द्रष्टुं न शक्नुमः अतएव सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वां सर्वपापेभ्यो मोक्षयिष्यामि मा शुच इति भगवद्गीतायाः अत्यन्तप्रमुखश्लोकः सर्वधर्मान् परित्यज्य माम् एकं शरणं व्रज अहम् एकः अस्मि शरणं व्रज अहं सर्वपापेभ्यः मोक्षयिष्यामि तादृश ग्यारण्टी तादृश निश्चयदार्ढ्यं वयं भगवद्गीतायां पश्यामः अतः भागवते 11 स्कन्धे 2 अध्याये वयं द्रष्टुं शक्नुमः धावन् निमील्य वा नेत्रे न स्खलेत् न पतेत् धैर्येण वयं गन्तुं शक्नुमः अतः भगवद्गीतायाः अनुसन्धानेन भगवद्गीतायाः विचारविमर्शेन समाजपरिवर्तनं साध्यं भवति तेन अस्माकं स्वप्नः विकसितभारतमिति वयं यत् स्वप्नं पश्यामः तस्य स्वप्नस्य शीघ्रसाक्षात्कारः भवति तत्र भगवद्गीता अपि एकं विशिष्टं साधनं भवति इत्यपि उक्त्वा विषय उपस्थापनात् अयं जनः विरमति अत्र अवकाशं दत्तवद्भ्यः सर्वेभ्यः कार्यकर्तृभ्यः अधिकारिभ्यः धन्यवादान् वितीर्य विरमामि जयतु संस्कृतं वदतु संस्कृतं जयतु भारतम् ಕನ್ನಡ ಭಾಷೆ ಸ್ವಲ್ಪ ಸ್ವಲ್ಪ ಗೊತ್ತಿದ್ದರೂ ನಾನೀಗ ಸರಳ ಸಂಸ್ಕೃತದಲ್ಲಿ ಭಾಷಣ ಮಾಡಿದ್ದು